अतः श्री नवनागस्तोत्रम् हरिः ओम् अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा फलश्रुति एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः सन्तानां प्राप्यते मानं सन्तानस्य च रक्षकाः सर्वबाधाविनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले न पूजकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत् इति श्री नवनागस्तोत्रम् संपूर्णम्।